हा तर्हि कथं माद्रीसुतौ इति ह्रस्व एव पाठः इति हरदत्तः भर्गादित्वं वा कल्प्यम् इति तत्र उक्त्वा अग्रिमं सूत्रं प्रति गच्छामः। न प्राच्यभर्गः न प्राच्यभर्गादि यौधेयादिभ्यः इति सूत्रम्। न प्राच्यभर्गादि यौधेयादिभ्यः इति तत्र न प्राच्यभर्गादि यौधेयादिभ्यः इति द्विपदं सूत्रम्। द्विपदं सूत्रम् स्त्रियाम् इति अनुवर्तते, तद्राजाः इति अनुवर्तते, लुक् इति अनुवर्तते, जनपदशब्दात् क्षत्रियात् प्रत्ययः एतावत् अनुवृत्ति अस्ति। तद्राज प्रत्ययस्य लुक् लोपः न भवेत् इति अत्र वदति। तद्राज प्रत्ययस्य लुक् लोपः एभ्यः तद्राजस्य लुक् न। एभ्यः इत्युक्ते केभ्यः तत्र पुनः द्रष्टव्यं भवति। केभ्यः? प्राच्य इति तर्हि एकं किं भवति? क्षत्रियाभिधायी, क्षत्रियवाची, जनपदवाची, प्राग्देशीय शब्दः प्राच्य। प्राच्य इत्युक्ते प्राच्ये, प्राच्ये देशवाचकः। प्राच्यदेशे ये शब्दाः व्यवहारे सन्ति, प्राच्यदेशीयाः प्राग्देशीयाः शब्दाः। एवं पुनः किमस्ति? भर्गादि, एवं यौधेयादि, एतेषां किं न भवति इति? लुक् लोपः न भवति इति। तदेव पूर्वं वयं दृष्टवन्तः न, भर्गादित्वं वा कल्प्यम् इति। भर्गादिगणे, भर्गादिगणस्य एवं वैशिष्ट्यं नाम तत्र लुक् लोपः न भवति इति अस्ति। तर्हि सूत्रे किमस्ति एकवारं पुनः पश्यतु। क्षत्रियवाची, जनपदवाची, प्राग्देशीय शब्दाः प्राच्यदेशे व्यवहारे सन्ति, प्राच्यशब्दाः। अनन्तरं भर्गादिगणपठितशब्दाः, पुनः यौधेयगणपठितशब्दाः। तेभ्यः किं भवति? एतेभ्यः तद्राजस्य न लुक् भवति, लुक् निषेधः अस्ति। तत्र लुक् एवमस्ति। तस्य उदाहरणेन स्पष्टं पश्यामः वयं। प्रथममस्ति किमस्ति? प्रथमः शब्दः अस्ति पाञ्जाली इति शब्दः। पाञ्जाली इति शब्दः पञ्जालदेशस्य राजकुमारी, पञ्जालानाम् अपत्यं स्त्री पाञ्जाली इति अस्ति। पञ्जालानाम् अपत्यं स्त्री प्राच्यशब्दस्य उदाहरणमस्ति। पञ्जालानाम् अपत्यं स्त्री इति पञ्जालशब्दः। पञ्जालशब्दात् अन्यप्रत्ययः, जनपदशब्दात् क्षत्रियाद् अन्य, जनपदशब्दात् क्षत्रियात् अन्य इति अन्यप्रत्ययः। जनपदशब्दात् क्षत्रियाद् अन्य इति अन्यप्रत्ययः। तर्हि पञ्जाल अन्य इति भवति। तत्र अतश्च इति सूत्रम्, अतश्च इति सूत्रेण किं भवितुम् अर्हति? अतश्च इति सूत्रेण तत्र लुक् लोपः भवितुम् अर्हति। अतश्च इति सूत्रेण लुक् लोपः भवितुम् अर्हति। प्राप्ते, अतश्च इति सूत्रेण लुक् लोपे प्राप्ते तस्य अनेन सूत्रेण निषेधः। अनेन सूत्रेण तस्य लुकः निषेधः। न प्राच्यभर्गादि यौधेयादिभ्यः इति सूत्रेण तस्य निषेधः। तर्हि निषेधे किं? तत्र पञ्जाल, अनन्तरं किं भवति? अन्य, ञकारः इक्त, आदिवृद्धि, पाञ्जाल
यस्येति च इति सूत्रेण अकारलोपे पाञ्जाल अ पाञ्जाल तस्मात् किं भवति अन्यप्रत्ययः अस्ति इति कृत्वा तत्र पञ्जालशब्दः शार्ङ्गरवादिगणे पठितः शब्दः तर्हि शार्ङ्गरवाद्यान्यः ङीन् इति सूत्रम् शार्ङ्गरवाद्यान्यः ङीन् स्त्रीत्वविवक्षायां ङीन् प्रत्ययः भवति पाञ्जाल ङीन् नकार नकारयोः इत्लोपे पाञ्चाल इ पुनः यस्येति च इति अकारलोपः पाञ्चाल इ पाञ्जाली इति प्रातिपदिकम् तथा एवं प्रयोगः पाञ्चाली इति प्रयोगः भवति पाञ्चाली सुप्रत्यये तस्य लोपे पाञ्चाली इति शब्दः वैदर्भी इति अग्रिमं रूपं वैदर्भी इति एषः एवमेवं प्रयोगः वैदर्भी विदर्भानाम् अपत्यं स्त्री वैदर्भी आदिवृद्धि इत्यादिकं सेम् पाञ्चाली इव भवति प्रक्रिया भवन्तः कर्तुं शक्नुवन्ति अंगदेशस्य राजकुमारी इति आङ्गी अंगानाम् अपत्यं स्त्री अंगानाम् अपत्यं स्त्री इति अंगानाम् अपत्यं स्त्री इति आङ्गी समानं तत्र विशेषतया किमपि न मगधानाम् अपत्यं स्त्री इति मागधी इति मगधानाम् अपत्यं स्त्री इति मागधी इति शब्दः एते प्राच्याः एते सर्वे प्राच्य शब्दाः वैदर्भी पाञ्चाली आङ्गी वाङ्गी वङ्गानाम् अपत्यं स्त्री इति वाङ्गी वङ्गदेशस्य राजकुमारी इत्यर्थे वाङ्गी इति प्रयोगः राजकुमारी अस्ति सापि आङ्गी अपि राजकुमारी अस्ति अस्तु मागधी इति एते प्राच्याः भर्गादिगणे भार्गी कारुषी कैकेयी इति शब्दत्रयम् भार्गी इति शब्दः भार्गी इति भर्गदेशः भर्गदेशः तत्र भग्ग भग्ग इति वदति बौद्धधर्मानुसारं तेषां विवरणे बौद्धसाहित्ये भर्गस्य भग्ग इति अस्ति शिंशुमारगिर इति तेषां राजधानी आसीत् भर्गाणां तर्हि भर्गाणां किमस्ति भर्गाणाम् अपत्यं स्त्री भर्गाणाम् अपत्यं स्त्री इत्यर्थे भार्गी इति भर्गाणाम् अपत्यं स्त्री इति भार्गी तत्रापि एवमेव कारुषी इति अस्ति कारुषी कारुषाणाम् अपत्यं स्त्री इति कारुषी कारुषी इत्यस्य उल्लेखः कुत्रापि नास्ति कैकेयी इति अस्ति कैकेयी इति अस्ति कैकेयी इत्यस्य केकयानां राजकुमारी केकयानाम् अपत्यं स्त्री केकयानाम् अपत्यं स्त्री कैकेयी केकयानाम् अपत्यं स्त्री इति कैकेयी केकयम् इति इदानीन्तन गुजरात् मध्ये भवति कैकेय कैकेय इति वदति केकय शब्दः अस्ति गणे इदानीं कैकेय इति वदति तत्र इति तर्हि तत्र द्व्यज्यलक्षण अण् भवति द्व्यज्यलक्षण अण् भवति तत्र
तदनन्तरं किं भवति तत्र उभयत्रापि भर्गशब्दस्य किं भवति किं द्व्यजलक्षण अण् भवति अनन्तरं कारुषी कैकेयी इत्यत्र किं भवति जनपदशब्दात् क्षत्रियादन्य इति अन्य भवति तर्हि एतेषां लुक् लोपः भवितुमर्हति परन्तु तस्य निषेधः क्रियते तत्र अनन्तरं ङीष् जातेरस्ति विषयात् अयोपधात् इति ङीष् प्रत्यये तत्र किं भवति स्त्रीलिङ्गे किं किं रूपं भवति भार्गी कारुषी कैकेयी इति अस्ति केकयी इत्यत्र तु किं वदति जन्यजनकभावलक्षणे पुंयोगे ङीष् इति केकयी शब्दः केकयस्य अपत्यं कन्या इति क्षत्रियस्य केकयदेशस्य राणी इति अर्थः नास्ति तत्र केकयस्य अपत्यं कन्या इति अर्थः तेन तत्र पुंयोगादाख्यायाम् इति तदेव जन्यजनकभावः इति न तु तत्र किं नास्ति राणी इत्यर्थः नास्ति जन्यजनकभावः इत्युक्ते केकयस्य अपत्यं कन्या इत्यर्थे तत्र अस्ति तेन किं भवति पुंयोगादाख्यायाम् इति सूत्रस्य जन्यजनकभावलक्षणे पुंयोगे ङीष् जन्यजनकभावलक्षणे तत्र केकयी इत्यत्र तु किमस्ति जन्यजनकभावलक्षणे पुंयोगे ङीष् इति अस्ति तर्हि कन्या इत्यत्र पुंयोगलक्षण इति न भवति तेन कारणेन तत्र गौरादिगणे पाठः अस्ति इति कृत्वा ङीष् भवति कैकेयी इति भवति भाष्यकारस्य मतं तु भाष्यकारः तद् अङ्गीकरोति अर्थात् भाष्यकारः वदति तत्र दाम्पत्यभावमपि स्वीकर्तुं शक्यते इति दाम्पत्यभावमपि स्वीकर्तुम् अभीष्टमस्ति तस्य केवलं जन्यजनकभावः इति नास्ति अर्थात् न भाष्यकारस्य मतं तु जन्यजनकभावः न जन्यजनकभावलक्षणे पुंयोगे ङीपिति अर्थात् दाम्पत्यभावः अभीष्टः इति तस्य आशयः एवमस्ति पित्रा सह अपत्यार्थे स्त्रीत्वविवक्षायां पुंयोगादाख्यायाम् इति ङीष् भवति इति आचार्यस्य भाष्यकारस्य मतं तदेव केकयी इत्यत्र जन्यजनकभावलक्षणे पुंयोगे ङीष् इति वस्तुतः पुंयोगादाख्यायाम् इत्यत्र जन्यजनकभावस्य विवक्षा नास्ति परन्तु भाष्यकारस्य मतं तत् शक्यते इति तदर्थमेव एतद् वाक्यं तत्र विशिष्टं दत्तं केकयी इत्यत्र किमस्ति इति जन्यजनकभावलक्षणे किं पुंयोगे ङीष् इति भाष्यकारमतमेतत् भाष्यकारमतं तद्दर्शयितुं तद्वाक्यम् युधा इति शब्दः शुक्रा इति शब्दः युधा शुक्रा आभ्यां द्व्यचः इति ठक् प्रत्ययः के शब्दाः यौधेयी अनन्तरं यौधेयी इति शब्दः अस्ति शौक्रेयी इति शब्दः अस्ति शब्दद्वयं तर्हि तस्य विवरणं करोति इदानीं तत्र किं भवति यौधेयी इति शौक्रेयी इति शब्दयोः किं भवति इति किञ्चित् तत्र प्रथमं तु शब्दं पश्यामः किं भवति यौधेयः यौधेयानाम् अपत्यं स्त्री यौधेय इत्येव मूलशब्दः यौधेयः इत्येव गणः तत्र यौधेयः इत्येव गणः अस्ति तर्हि यौधेयानाम् अपत्यं स्त्री इत्यर्थे
यौधेयानाम् अपत्यं स्त्री इत्यर्थे यौधेयसङ्घः इति भवति। बहु प्रसिद्धमस्ति प्रदेशः। रोहतक् रोहतक् इति प्रदेशः अस्ति खलु, तदस्ति वस्तुतः यौधेयप्रदेशः। इदानीन्तन रोहतक् तस्य एतस्य राजधानी आसीत् यौधेयस्य। तत्र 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 रजपुत्राणां प्रदेशः यौधेयाः ते सर्वे। युद्ध रजपुत् इति वदति खलु, रजपुत् रजपुत् इत्युक्ते किमस्ति, रजपुत्राः। इदानीं आधुनिकनामं जोहिये इत्यादिकं वदन्ति तेषां कृते। तर्हि ते सन्ति तत् यौधेयाः। तर्हि यौधेयानां यावत्यं स्त्री यौधेयी। शौक्रेयः तत् वस्तुतः तस्मिन् विषये अधिकविवरणं नास्ति। कुत्रचित् तत्रैव स्थानमस्ति शौक्रेयः। शौक्रेयाणाम् अपत्यं स्त्री इति शौक्रेयी इति। यौधेय शब्दात् अन्य, शौक्रेय शब्दात् अन्य। पर्श्वादि यौधेयादिभ्यो अणञौ इति सूत्रं, तेन तत्र प्रत्ययः भवति। तत्र पुनः अन्य, तस्य तद्राजसंज्ञा ज्ञातयस्तद्राजाः इति तद्राजसंज्ञा। तेन कारणेन तत्र तद्राजस्य लोपः भवितुमर्हति। तत्र लुक्लोपस्य अनेन सूत्रेण निषेधः। एवमस्ति। उभयत्रापि किं भवति, तत्र तद्राजसंज्ञा भवति। तद्राजसंज्ञा भूत्वा तद्राजसंज्ञा भवति चेत् तत्र किं भवति, लुक् प्राप्ते तस्य अनेन सूत्रेण निषेधः। तर्हि यौधेय इति भवति। शार्ङ्गरवादिगणे अस्ति इति कृत्वा शार्ङ्गरवाद्यञो ङीन् इति सूत्रेण ङीन् प्रत्ययः, ङीन् प्रत्ययो भूत्वा यौधेयी इति रूपं भवति। एवमेव किं भवति, शौक्रेयी इत्यपि रूपं भवति। इति एकः प्रकारः। पुनः इति प्रसङ्गवशात् यौधेय शब्दस्य अपरापि निष्पत्तिः तत्र दर्शयति। युधा ठक् इति अस्ति। युधा इति शब्दः, तस्मात् ठक् प्रत्ययः। ठक् प्रत्ययस्य एय आदेशः, ठ इत्यस्य एय आदेशः कित् अस्ति इति कृत्वा आदिवृद्धि। तर्हि एवं यौधेय इति अपि शब्दनिष्पत्तिः। एवं शुक्रशब्दात् शौक्रेय इत्यपि निष्पत्तिं तत्र दर्शयति। तस्मिन् विषये अहं श्वः वदामि। इदानीं बहु अभवत्। अद्य वयम् अत्र स्थगयामः। निरञ्जन।